नमः श्री यतिराजाय विवेकानंद सूरये सच्चित्सुख स्वरूपाय स्वामिने श्री गुरुभ्यो नमः। हरिः ओम। यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्तां शारदां प्रणमाम्यहम्। नमः श्री शंकरानंद गुरुपादाम्बुजन्मने सविलास महामोह ग्राह ग्रासैक कर्मणे। श्रूयते खलु? आरम्भं कुर्मः। महोदय श्रूयते। अस्तु। नमः श्री शंकरानंद गुरुपादाम्बुजन्मने सविलास महामोह ग्रासैक कर्मणे। गतदिने आनन्दमयकोशपर्यन्तं निरूपणं जातं। तत्र अन्ते इदमुक्तं काचित् वृत्तिः यत्र आनन्दः प्रतिबिम्बते आनन्दप्रतिबिम्बोपेता वृत्तिरेव आनन्दमयकोशः इत्युच्यते इति पूर्वमुक्तम्। यस्य प्रतिबिम्बः जायते तत्र प्रतिबिम्बभूतः आनन्दस्तु आनन्दमयः। प्रतिबिम्बभूतः आनन्दमयः यः बिम्बभूतः आनन्दः स एव वस्तुगत्या आनन्दः, स एव आत्मा। प्रतिबिम्बः कदाचित् जायते अनन्तरं नश्यति। बिम्बस्तु न तथा, सर्वदा भवति। यथा लोके दर्पणे मुखस्य प्रतिबिम्बः जायते, कदाचित् सः प्रतिबिम्बः भवति अनन्तरं नश्यति। किन्तु वस्तुगत्या यन्मुखं बिम्बभूतं तत्तु सर्वदा वर्तते एव। तद्वत् इहापि यः बिम्बभूतः आनन्दः स एव आत्मा इत्येतावत्पर्यन्तं पूर्वमुक्तम्। तत्र शङ्का क्रियते, ननु देहमुपक्रम्य निद्रानन्दान्तवस्तुषु मा भूदात्मत्वमन्यस्तु न कश्चिदनुभूयते। अस्मिन् श्लोके शङ्का कृता। का शङ्का? पञ्चकोशाः उक्ताः देहम् आरभ्य। देहम् उपक्रम्य निद्रानन्दान्तवस्तुषु आत्मत्वं मा भूत्, अन्यस्तु कश्चित् न अनुभूयते। अन्नमयाद्यानन्दमयान्तानां कोशानाम् उक्तैर्हेतुभिः आत्मत्वं न घटते चेत् मा घटिष्ठ, अन्यस्तु आत्मा अनुपलभ्यमानत्वात् नैव सम्भवति इति। अन्नमय प्राणमय मनोमय विज्ञानमय आनन्दमयाः एते कोशाः न तु आत्मानः इति पूर्वं साधितम्। अस्तु, तेषाम् अनात्मत्वं भवतु, किन्तु तेषाम् अनात्मत्वं वदता भवता आत्मा अन्यः कः वर्तते इति दर्शनीयम्। अन्यः आत्मा ज्ञातश्चेत् तर्हि एते वस्तुगत्या आत्मानो न भवन्ति, एते तु अनात्मानः इति निश्चेतुं शक्यते। किन्तु एतावत्पर्यन्तं यन् निरूपणं कृतम्, अत्र सर्वत्रापि
कोऽपि आत्मा नास्ति, अन्यस्तु आत्मा नानुभूयते, तर्हि आत्मा कः? ये लोके प्रसिद्धाः सन्ति देहादारभ्य आनन्दमयपर्यन्तं तेषाम् आत्मत्वं निराकृतम्। अन्यः आत्मा नैव अनुभूयते। तर्हि इदानीं किं प्रसक्तम्? आत्मा भावः प्रसक्तः, अथवा तेषामेव मध्ये कस्यचित् आत्मत्वं वक्तव्यम् इत्यायाति खलु इति आक्षिपति। ननु ननु इति आक्षेपस्य द्योतनार्थम्। देहम् उपक्रम्य इत्युक्तौ स्थूलदेहः निद्रानन्दान्तवस्तुषु, निद्रानन्दः इत्युक्तौ निद्रा शब्दः प्रकृते सुषुप्तिपरः। सुषुप्त्यानन्दः इत्युक्तौ आनन्दमयः इत्येव अर्थः। तावत्पर्यन्तं ये वस्तुषु इत्युक्तौ प्रकृते कोशेषु आत्मत्वं माभूत्। निद्रा इति शब्दः सुषुप्तौ अनेकत्र प्रयुज्यते। यद्यपि तत्तच्छास्त्रे अथवा तस्मिन् तस्मिन् प्रकरणे अस्य अर्थः अन्यथा उच्यते। यथा स्वप्ने या अविद्यमानानां विषयाणां प्रतीतिर्जायते तत्र कारणीभूतः कश्चन दोषः निद्रा इत्युच्यते। अन्यत्र तु सुषुप्तिः इत्यस्मिन् अर्थे निद्राशब्दः प्रयुज्यते। यथा माण्डूक्यकारिकायां स्वप्ननिद्रायुतौ आद्यौ प्राज्ञस्त्वस्वप्ननिद्रया इत्युच्यते। तत्र निद्रा नाम का भवति इति चेत् सुषुप्तिरेव निद्रा इत्युच्यते। तदेव अज्ञानम्। एवञ्च प्रकृते निद्रानन्दः इत्युक्तौ यः आनन्दः सुषुप्तौ स्फुटम् अनुभूयते, आनन्दमयः, सः विवक्षितः। तेषु आत्मत्वं माभूत्, अन्यस्तु न कश्चिद् अनुभूयते, अन्यः आत्मा कोऽपि नानुभूयते इति आक्षेपे सति परिहरति बाढं निद्रादयः सर्वे नुभूयन्ते न चेतरः तथाप्येते अनुभूयन्ते येन तं को निवारयेत्। सिद्धान्ति वदति बाढम् इत्युक्तौ सत्यं, भवता यदुक्तम् अन्यः कश्चित् एतेभ्यः पञ्चभ्यः अतिरिक्तः न अनुभूयते इति सत्यमेव। बाढं निद्रादयः सर्वे अनुभूयन्ते न च इतरः, निद्रादयः अनुभूयन्ते इतरस्तु अन्यः न अनुभूयते इति यदुक्तं तत् तथैव। तथाप्येते अनुभूयन्ते येन, तथापि एते पञ्च येन अनुभूयन्ते तं को निवारयेत्। एते पञ्च अनुभूयन्ते, अनुभूयन्ते इत्युक्तौ केन अनुभूयन्ते इति झटिति प्रश्नः भवति। यथा घटः अनुभूयते इत्युक्तौ घटः अनुभूयते, घटः दृश्यते, तर्हि कश्चन द्रष्टा भवेत् खलु, अन्यथा घटः अनुभूयते इति कथं? गम्यते इत्युक्तौ कश्चन गन्ता भवेदेव। एवमेव अनुभूयते अथवा अनुभूयन्ते इति यदा उच्यते केन अनुभूयते इति झटिति प्रश्नः भवति। तदा येन एते सर्वे अनुभूयन्ते स एव आत्मा। इदं पूर्वमुक्तं जाग्रति स्वप्ने सुषुप्तौ सर्वास्वपि अवस्थासु अनुगतः। कः सः? स एव आत्मा। सः जागृत्कालिकं प्रपञ्चम् अनुभवति, स्वप्नम् अनुभवति, सुषुप्तिम् अनुभवति, अथवा तेन आत्मना इमे सर्वेपि अनुभूयन्ते। यद्ययम् आत्मा न स्यात्, अनुभविता न स्यात्, अनुभवस्य कर्ता न स्यात्, तर्हि ते कथम् अनुभूयेरन्? कश्चित् गन्ता नास्ति चेत् तर्हि गम्यते इति कथम्? तद्वदत्र कश्चन अनुभविता अस्ति, स एव आत्मा, तस्मादेव एते सर्वे पञ्चतेन अनुभूयन्ते। यथा लोकेपि देवदत्तः इति कश्चित् पुरुषः, तस्य पुरतः इदानीं घटः पटः इत्येवं पञ्चवस्तूनि सन्ति।
तानि पञ्चवस्तूनि तेन अनुभूयन्ते। यदि देवदत्त एव न स्यात् तर्हि तेषां घटपटादीनाम् अनुभविता कः? अनुभव एव न स्यात्। ते अनुभूयन्ते इति वक्तुं न शक्यते। तद्वत् यस्मात् देहः प्राणः मनः इत्येवम् एते पञ्च येन अनुभूयन्ते सः कश्चिद् वर्तते, स एव आत्मा। तं को निवारयेत्? को निवारयेत् तो आक्षेपे किं शब्दः? को वा निवारयेत्? केनापि निवारयितुं निराकर्तुं न शक्यते सः। व्याख्याने निद्रा, अत्र निद्रा शब्देन निद्रानन्दो लक्ष्यते, आनन्दमयः लक्ष्यते। निद्रादयः देहान्ताः उपलभ्यन्ते, अन्यः न अनुभूयते इति यदुक्तं तत् सत्यम्। अतः अनुभविता आत्मा अपि अन्येन अनुभूयते इति अस्माभिर्नोच्यते। कथं तर्हि तदतिरिक्तस्य आत्मनः अङ्गीकारः इत्यतः आह तथापि इति अन्यस्य अनुपलभ्यमानत्वेपि यद्बलादेतेषाम् आनन्दमयादीनाम् उपलभ्यमानता भवति, सः अनुभवः कथं नाङ्गीक्रियते इत्यर्थः। यस्य सत्त्वादेव इमे पञ्च सर्वे अनुभूयन्ते तस्य निराकरणं कथं कर्तुं शक्यते? यथा लोकेपि अत्र आधुनिककाले बहवः दृष्टान्ताः दातुं शक्याः। विद्युत् का भवति दर्शय इत्युक्तौ तदानीं तु तत्र कश्चन दण्डदीपः भवति अथवा अन्यानि कानिचित् यन्त्राणि भवेयुः। तेषां मध्ये यन्त्रः दृश्यते अथवा दण्डदीपः दृश्यते, अन्यानि च उपकरणानि यानि विद्युदा स्वकार्यं कुर्वन्ति तानि उपकरणान्यपि दृश्येरन्। अत्र विद्युत् का इति पृष्टे सति किं वक्तव्यं? विद्युत् नैव दृश्यते, तथापि विद्युतः अभावे इमानि सर्वाणि उपकरणानि स्वस्वकार्यं न कुर्वन्ति। यस्माद् विद्युद् वर्तते तस्मादेव ते स्वस्वकार्ये प्रवृत्ता भवन्ति। अतः विद्युन्नास्ति न दृश्यते इति निराकर्तुं न शक्यते। तद्वत् आत्मा अस्ति, तस्मादेव एतेषां पञ्चानाम् अनुभवो जायते। तत्रापि अयं विशेषः, अनुभवः जायते इत्युक्तौ कश्चन अनुभविता वर्तते, तस्य तद्विषयकः अनुभवः जायते इति अनुभवः अनुभविता इति भेदः आपादतः प्रतीयते। किन्तु अत्र अनुभवापेक्षया अनुभवाश्रयः अन्यः अस्ति, स एव अनुभविता इति न। कुतः? ज्ञानस्वरूपः आत्मा, अनुभवस्वरूपः आत्मा। तर्हि अनुभव अतिरिक्ततया सः नास्ति, सः स्वयम् अनुभवस्वरूपः। अनुभवस्वरूपः सन् सः तत्तद्घटपटादिविषयान् अपि अनुभवति। तत्र कथं भवति? एका व्यवस्था भवति, अनुभवस्वरूपः आत्मा, तथापि अन्तःकरणवृत्तिरूपः अन्यः अनुभवः जायते। स एव लोके अनुभवः इति वा ज्ञानम् इति वा प्रसिद्धः। वस्तुगत्या अनुभवः स्वयं नित्यः, अत एव न उत्पद्यते, उत्पत्तिरहितः। तथापि अन्तःकरणवृत्तौ तस्य अनुभवस्य चैतन्यस्य प्रतिबिम्बः जायते चेत् तदा अनुभवः जातः, ज्ञानं जातम् इति व्यवहारमात्रम्। यथा लोकेपि देहे जायमाने आत्मा जायत इव कश्चन जीवः उत्पन्नः इति चिन्तयन्ति लोकाः। वस्तुतः तत्र किं वर्तते? जीवः न जायते, किन्तु देहः जायते। तद्वदेव ज्ञानम् उत्पन्नम्, अनुभवः उत्पन्नः इत्युक्तौ तत्र किं भवति? अन्तःकरणवृत्तिः जायते, न तु केवलं ज्ञानं, न वा केवलः अनुभवः। केवलः अनुभवः अथवा केवलं ज्ञानं तत्तु सर्वदा भवति, किन्तु अन्तःकरणवृत्तौ तस्य प्रतिबिम्बः जायते, अन्तःकरणवृत्तिश्च उत्पद्यते इति व्यवस्था कृता। एवञ्च वेदान्तरीत्या अत्र ज्ञानद्वयं भवति। एकं तु
आत्मनः स्वरूपभूतं ज्ञानं नैव उत्पद्यते न वा नश्यति। अपरं ज्ञानं किं भवति? अन्तःकरणवृत्तिरूपम् अथवा अन्तःकरणवृत्तौ प्रतिफलितचैतन्यरूपं तत्तु जायते नश्यति इति अनयोर्भेदः। एवञ्च यस्मात् अनुभवस्वरूपः आत्मा अस्ति तस्मादेव पञ्चकोशानाम् अनुभवो जायते। यद्यनुभवस्वरूपः आत्मा न स्यात् तर्हि एते पञ्चकोशाः नैव अनुभूयेरन्। इममेव अर्थम् अनेकेषु श्लोकेषु कथयति अग्रे। ननु उक्तेभ्यः अन्यः आत्मा यदि विद्यते तर्हि उपलभ्येत, नोपलभ्यते, अतः नास्ति इत्याशङ्क्याः। एवं सः शङ्कते, उक्तेभ्यः आत्मा यदि अस्ति तर्हि कुतो नानुभूयते? अननुभूयमानमपि अङ्गीकर्तव्यमिति नियमो नास्ति। यतः लोके किञ्चित् वस्तु वर्तते, किञ्चित् नास्ति इति कथं वयं व्यवहरामः? यदि सः अनुभूयते तर्हि अस्ति, प्रत्यक्षेण वा प्रमाणान्तरेण वा अनुभूयते तर्हि तद्वस्तु वर्तते। अनुभवः न जायते, तद्विषयकः अनुभवः न जायते तर्हि तद्वस्तु नास्ति। अत एव शशविषाणम् इत्युच्यते। शशविषाणम् इति तु किञ्चित् वस्तु लोके नास्ति। कुतः? केनापि कदापि कुत्रापि नैव अनुभूयते। तथा च यद्यस्ति तदनुभूयते, यन्न अनुभूयते तन्नास्ति इति भ्रान्त्या शङ्कते। वस्तुगत्या एवं नियमो नास्ति। यदस्ति तदनुभूयते, यन्न अनुभूयते तन्नास्ति इति व्याप्तिः नास्ति वस्तुगत्या। तथापि तथा भ्रान्त्या सह पृच्छति। उक्तेभ्यः अन्यः आत्मा यदि विद्यते तर्हि उपलभ्येत, नोपलभ्यते, अतो नास्ति इति आशङ्का। तदा समाधानमुच्यते, स्वयमेवानुभूतित्वात् विद्यते नानुभाव्यता, ज्ञातृज्ञानान्तराभावात् अज्ञेयो न त्वसत्तया। आत्मा स्वयमेव अनुभूतित्वात्, अनुभूतिः अनुभवः, आत्मा स्वयमेव अनुभवस्वरूपः। अतः अनुभवस्य विषयो न भवति। यः यत् स्वरूपः सः तस्यैव विषयः न भवति। यथा लोके दीपः प्रकाशस्य विषयः भवति वा, दीपः प्रकाश्यते वा इति विचार्यमाणे स्वयं प्रकाशस्वरूपत्वात् दीपस्य अन्येन केनचित् सः न प्रकाश्यते। घटः प्रकाश्यते खलु इति चेत् सत्यं, घटः स्वयं प्रकाशस्वरूपो न, तस्मादन्येन दीपेन प्रकाश्यते। दीपस्तु न तथा, स्वयमेव प्रकाशस्वरूपः अन्येन न प्रकाश्यते। एवमेव प्रकृते यत् स्वयं अनुभवरूपं नास्ति तत् अन्येन अनुभूयते। यत्तु स्वयमेव अनुभवरूपं तत् अन्येन नानुभूयते। स्वयमेव अनुभूतित्वात् विद्यते न अनुभाव्यता, अनुभाव्यता न विद्यते। अनुभाव्यता नाम अनुभवविषयता। अनुभाव्यः अनुभवविषयः, तस्य भावः अनुभाव्यता। आत्मनः स्वयमेव अनुभूतिस्वरूपत्वात्, अनुभवस्वरूपत्वात् स आत्मा पुनः अनुभवस्य विषयो न भवति। ज्ञातृ ज्ञानान्तराभावात् अज्ञेयः न त्वसत्तया। अत्र व्याख्यानम् आनन्दमयादीनां साक्षिणः अनुभवस्वरूपत्वादेव अनुभाव्यत्वं नास्ति इति। अयं साक्षी इत्युच्यते। योऽयम् अन्यत् सर्वं जानाति, स्वयम् अनुभवरूपः सन्, स्वयम् अनुभवरूपः सन् कश्चिदात्मा अन्यत् सर्वं जानाति, अनुभवति, स एव आत्मा साक्षी इति नामान्तरेण उच्यते। अतः तस्य अनुभाव्यत्वम्, अनुभवविषयत्वं नापेक्षितम्। ननु अनुभवरूपत्वेपि अनुभाव्यत्वं कुतो न स्यात् इत्याशङ्क्याः ज्ञातृति।
आत्मा अनुभवरूपः भवतु तथापि कुतः नानुभूयेत इति शङ्कायाम् उच्यते ज्ञातृज्ञानान्तरमभावादज्ञेयः। तस्यापि अर्थः ज्ञाता च ज्ञानं च ज्ञातृज्ञानी द्विवचनम्। अन्ये ज्ञातृज्ञाने ज्ञातृज्ञानान्तरे अन्यत्वनं वनान्तरम् अन्ये ज्ञातृज्ञाने ज्ञातृज्ञानान्तरे तयोरभावात् तयोरभावः तस्मादज्ञेयः ज्ञात विषयो न भवति इति ज्ञात्राद्यभावाद्वा न ज्ञायते स्वस्यैव असत्वाद्वा किमत्र निगमने कारणम् इत्यतः न त्वसत्य इति अग्रे गच्छति। एवञ्च ज्ञातृज्ञानान्तराभावात् इत्यस्य अयमर्थः ज्ञातृज्ञानयोः अन्ययोः अभावात् आत्मा ज्ञेयो न भवति अज्ञेयो भवति ज्ञानविषयो न भवति। यतः किञ्चित् वस्तु कदा ज्ञानविषयः भवति अन्यत् ज्ञानं स्यात् अन्यः ज्ञाता च स्यात्। यथा घटः ज्ञेयो भवति अथवा ज्ञानविषयो भवति। तत्र घटापेक्षया अन्यत् ज्ञानं वर्तते देवदत्तरूपः अन्यः ज्ञातापि अस्ति इति ज्ञातृज्ञानयोः अन्ययोः सत्त्वे एव इदं ज्ञेयं भवति। एवञ्च यत्र ज्ञेयत्वं तत्र ज्ञात्रान्तर ज्ञानान्तरसत्त्वम्। यः ज्ञेयः पदार्थः सः अन्येन ज्ञात्रा सहिता भवति अथवा अन्येन ज्ञानेन सहिता भवति। प्रकृते तु आत्मनः अतिरिक्ततया अन्यः ज्ञाता कोऽपि नास्ति। अग्रिमश्लोकेषु अयमर्थः विस्तरेण स्फुटीक्रियते। आत्मैव ज्ञानस्वरूपः स एव अन्तःकरणवृत्तिरूपज्ञानस्य आश्रयः सन् ज्ञाता इत्यपि उच्यते। किन्तु एतदपेक्षया अन्यः ज्ञाता कोऽपि नास्ति। तथैव ज्ञानमपि नास्ति। यत् ज्ञानं वर्तते किं तत् अन्तःकरणवृत्तौ आत्मस्वरूपभूतचैतन्यस्य यः प्रतिबिम्बः अथवा आत्मस्वरूपभूतचैतन्यस्य प्रतिबिम्बेन समन्विता या वृत्तिः तदेव ज्ञानम्। एवञ्च कथञ्चिदपि आत्मस्वरूपादतिरिक्तं तन्न भवति। एवञ्च अन्यत् ज्ञानं नास्ति अन्यः ज्ञातापि नास्ति। तर्हि ज्ञातृज्ञानयोः अन्ययोः अभावे कथं वा आत्मा ज्ञायेत। अतः व्याप्तिरुक्ता यत्र ज्ञेयत्वं तत्र ज्ञानान्तरज्ञात्रान्तरसत्त्वम्। प्रकृते च अन्यः ज्ञाता नास्ति अन्यज्ञानं च नास्ति तस्मात् आत्मा अज्ञेयः। तत्र अग्रिमपृष्ठे वर्तते विषयः। एवं व्याख्यानं कृतं न भवति अन्ये ज्ञातृज्ञाने ज्ञातृज्ञानान्तरे तयोरभावः तस्मादज्ञेयः ज्ञातविषयो न भवति इति अस्मात् अज्ञेयः ज्ञातविषयो न भवति इति जातम्। ज्ञात्राद्यभावाद्वा न ज्ञायते स्वस्यैव असत्त्वाद्वा किमत्र निगमने कारणम्। एवं शङ्का पूर्वपक्षिणं पृच्छति सिद्धान्ती। आत्मा नास्ति इति वदतः भवतः कोऽभिप्रायः न ज्ञायते इति वा आत्मैव नास्ति इति वा। तत्र न ज्ञायते इति तु सत्यं ज्ञानविषयः न भवति इति तु सत्यं किन्तु अभावात् इति तु न वक्तव्यम्। आत्मा नास्ति तस्मादेव न ज्ञायते इति तु न वक्तव्यम्। किमत्र निगमने कारणम् इत्यतः न स्वसत्तया असत्तया आत्मा अज्ञेयः इति न मन्तव्यम्। इदानीं शशविषाणम् इति एकः पदार्थः अथवा यथा वयम् इदानीम् एकस्मिन् देशे एकस्मिन् द्वीपे वा स्मः अन्यस्मिन् देशे अथवा अन्यस्मिन् द्वीपे तत्रापि जनाः सन्ति किन्तु अस्माभिर्न दृश्यन्ते।
एवञ्च अस्मद्दृष्टिपथादन्यत्र बहवः विषयाः भवन्ति चेदपि ते अस्मद्दृग्गोचरा न भवन्ति, तावता ते न सन्ति इत्यर्थो न। अस्माकं दृष्टिविषयाः न भवन्ति। तद्वत् आत्मापि असत्तया अज्ञेयः इति न, नास्ति अतः न ज्ञायते इति न, अस्ति तथापि तदपेक्षया अन्यस्य ज्ञातुः अभावात् ज्ञानस्य च अभावात् अज्ञेयो भवति। निद्रानन्दादि साक्षित्वेन असत्त्वस्य पूर्वमेव निराकृतत्वात्। पूर्वस्मिन् श्लोके इदम् उक्तं यद्यात्मैव न स्यात् तर्हि प्रागुक्तानां कोशानां ज्ञाता कः, अनुभविता कः? अनुभवितोरभावात् तेषामेव असत्ता स्यात्। अतः अनुभविता आत्मा कश्चित् वर्तत एव। निद्रानन्दादि साक्षित्वेन अहम् एतावत्पर्यन्तं सुषुप्तः आसम्, अहम् एतावत्पर्यन्तं स्वप्नं दृष्टवान् इत्येवं कस्य वा परामर्शः जायते लोके? कश्चित् पुरुषः भवति। यदि तादृशः न स्यात्, अर्थात् साक्षिरूपः चैतन्यस्वरूपः आत्मा नास्ति इति स्वीक्रियताम्, तर्हि स्वप्नकालीनाः विषयाः सुषुप्तिकालीना वा विषयाः केन ज्ञाताः? तत्रापि स्वप्नेपि अथवा सुषुप्तौ अपि चैतन्यरूपः आत्मा स एव साक्षी, सः वर्तत एव। तस्मादेव अस्माभिः ज्ञायते स्वप्नो वा सुषुप्तिर्वा। तस्मात् आत्मा अस्ति, ज्ञानविषयो न भवति, तथाप्यस्ति। अग्रे अत्र अपरः दृष्टान्तः दीयते। माधुर्यादिस्वभावानाम् अन्यत्र स्वगुणार्पिणाम् स्वस्मिन् तदर्पणापेक्षा नो, स्वस्मिस्तदर्पणापेक्षा नो न चास्त्यन्यदर्पकम्। अनुभवरूपस्य आत्मनः अनुभाव्यत्वाभावे दृष्टान्तमाह। अनुभवरूपः आत्मा, अतः अनुभाव्यः अनुभवस्य विषयो न भवति इत्यत्र दृष्टान्तः। माधुर्यादिस्वभावानाम् अन्यत्र स्वगुणार्पिणाम्। लोके कस्मिंश्चित् पदार्थे माधुर्यम् अपेक्षितं चेत्, यथा इदानीं पानकस्य निर्माणं कर्तव्यं, तन्मधुरं भवेत्, तदर्थं किं कुर्मः? यस्मिन् पदार्थे माधुर्यं वर्तते तस्य योजनं कुर्मः, गुडस्य योजनं कुर्मः, शर्कराया वा योजनं कुर्मः, तदा तज्जलं मधुरं भवति। एवं लोके यत्र यत्र माधुर्यम् अपेक्षितं भवति तत्र माधुर्यस्वभावाः ये पदार्थाः ते योज्यन्ते चेत् यत्र योजनं जातं तदपि मधुरं भवति। किन्तु यदि तस्यैव माधुर्यम् अपेक्षितम्, अर्थात् गुडे वा शर्करायां वा माधुर्यम् अपेक्षितं चेत् तत्र वस्त्वन्तरस्य योजनं नापेक्षितं, स्वयमेव तन्मधुरं वर्तते। तर्हि गुडे माधुर्यार्थम् अन्यद् योजनीयं, कश्चन एवं वदेत्। किमिति? अत्र गुडे माधुर्यं नास्ति। कुतो नास्ति? यतः माधुर्यार्थम् अत्र शर्करा वा अन्यद्वा न योजितम् इति सा वदेत्। तदा तं प्रति किं वक्तव्यम्? भोः, इदं स्वयमेव मधुरं वर्तते, अत्र पुनः माधुर्यार्थम् अन्यत् माधुर्यस्वभावस्य अन्यस्य कस्यचित् योजनं नापेक्षितं, स्वयमेव एतत् मधुरं वर्तते इति बोधनीयम्। अत्र माधुर्यस्य योजनं न जातम्, अतः इदं मधुरं न इति व्याप्तिर्नास्ति। यत्र माधुर्यस्वभावस्य वस्त्वन्तरस्य योजनं न जातं तन्न मधुरम् इति वक्तुं न शक्यते। कुतः? गुडे वा शर्करायां वा यत्र स्वत एव माधुर्यं वर्तते तत्र वस्त्वन्तरयोजनं नापेक्षितम्। तद्वदिहापि घटपटादिषु इतरेषु अनुभवविषयत्वम् अपेक्षितं जडत्वात्, तावता आत्मनः अपि अनुभवविषयत्वं भवेदिति न वक्तव्यं। कुतः? स्वयमेव सः अनुभवस्वरूपः आत्मा।
माधुर्यादि स्वभावानाम् अन्यत्र स्वगुणार्पिणां स्वस्मिस्तदर्पणापेक्षा नो न चास्त्यन्यदर्पकम्। अत्र कथम् अन्वयः? माधुर्यादि स्वभावानां पदार्थानाम् इत्यर्थः। अन्यत्र स्वगुणार्पिणां माधुर्यादि स्वभावानां स्वस्मिन् तदर्पणापेक्षा नो नो इत्युक्तौ निषेधार्थे नास्ति इत्यर्थः। नो इति शब्दः न इति निषेधार्थे वर्तते। तत्र अग्रे किञ्चित् पदम् अस्ति इति कारणेन हसि चेत् सूत्रं भवति खलु, तद्रीत्या अग्रे कश्चन वर्णः अस्ति इति कारणेन नः इति विसर्गः पूर्वमासीत्, अनन्तरं नो इति जातम्, अतो लोरप्लुतादप्लुते इत्यादिकं तथा न। नो इति स्वयमेव इदं पदम् ओकारान्तमस्ति निषेधार्थे। तथा च स्वस्मिन् तदर्पणापेक्षा नो नास्ति इत्यर्थः। व्याख्याने आदिशब्देन अम्लादयो गृह्यन्ते। अन्यद् किञ्चित् अम्लादिकम् अथवा लवणत्वं यत्किञ्चित् यत् यत् स्वभावं तत् स्वस्मिन् तद्वत्वाय अन्यं नापेक्षते। माधुर्यादयः स्वभावाः सहजाः धर्मविशेषाः येषान्ते गुणादीनां ते माधुर्यादिस्वभावाः गुणादयः तेषाम् अन्यत्र कुत्र स्वसंसृष्टपदार्थेषु चणकादिषु यदा गुणादीनां योजनं भवति तदा तत्रापि माधुर्यम् आयाति। स्वगुणार्पिणां स्वस्य गुणस्य माधुर्यस्य अर्पणं क्रियते। स्वगुणान् माधुर्यादीन् अर्पयन्ति इति स्वगुणार्पिणः स्वगुण अर्पिण स्वस्य गुणं माधुर्यं तत् अर्पयन्ति ये ते स्वगुणार्पिणः तेषां स्वस्मिन् स्वस्वरूपे गुणादिलक्षणे तदर्पणापेक्षा नास्ति। गुणे माधुर्यस्य अपेक्षा नास्ति। अन्येन केनचित् आगत्य अन्यद्वस्तु अत्र संसृष्टं भवेत् तदा गुणे माधुर्यमायाति, यतः वस्त्वन्तरेण अर्पितम् इति नास्ति। तेषां माधुर्यादीनाम् अर्पणे सम्पादने अपेक्षा आकाङ्क्षा माधुर्यादिकं केनचित् सम्पादनीयम् इत्येवं रूपा आकाङ्क्षा गुणादिषु न भवति। नो नैव विद्यते। किञ्च अन्यदर्पकं नास्ति। गुणादीनां माधुर्यादिप्रदं वस्त्वन्तरं नास्ति इत्यर्थः। अर्थात् यदि गुणे माधुर्यम् अन्येन योज्यते तर्हि सम्पादकम् अन्यत् यत्किञ्चित् भवेत् चेदपि तदेतत् सजातीयमेव भवति इति कारणेन तस्य अत्र कृत्यं किमपि नास्ति। तदुच्यते न चास्त्यन्यदर्पकम् स्वस्मिन् नास्ति। तत्प्राप्तये अन्यदपेक्षितं विजातीयमपेक्षितं गुणस्य वा कर्तृत्वस्य वा अन्येन यदि माधुर्यस्य अर्पणं क्रियते तर्हि तत् अस्माभिः विजातीयं किन्तु विजातीयं नास्ति। अतः अन्यस्य माधुर्य अर्पकस्य वस्तुनः अभावात् गुणं यस्मात् गुणे माधुर्यं वस्त्वन्तरेण न योजितं तस्मादत्र माधुर्यं नास्ति इति यथा वक्तुं न शक्यते। तद्वदेव अनुभवविषयत्वम् आत्मनि नास्ति, अतः आत्मा नास्ति इति वक्तुं न शक्यते। एवं व्याप्तिर् नास्ति। का व्याप्तिः? यः अनुभवविषयः सः अस्ति, यः अनुभवविषयो न भवति सः नास्ति इति तु व्याप्तिरेव नास्ति। अन्यदर्पकं नास्ति। गुणादीनां माधुर्यादिप्रदं वस्त्वन्तरं नास्ति इत्यर्थः। पुनः अग्रे सदृष्टान्तं फलितमाह। दाष्टान्तिके मम अर्थं विजयति। अर्पकान्तरराहित्येप्यस्तेषां तत् स्वभावता मा भूत् तथानुभाव्यत्वं बोधात्मा तु नहीयते। अर्थः
माधुर्यादि समर्पक वस्त्वंतर अभावेपि येषां गुणादीनां माधुर्यादि स्वभावता यथा विद्यते स्वभावता एव माधुर्यं गुणादिषु वर्तते तर्हि का अपेक्षा अन्यस्य एवमेव आत्मनोपि अनुभव विषयत्वं मा भूत् अनुभव विषयत्वं नैव अपेक्षितं कुतः अनुभवरूपता तु भवत्येव अनुभवरूपता स्वयमेव वर्तते चेत् किं तत्र अनुभवविषयत्वेन प्राप्तव्यं वर्तते यत् स्वयमेव वर्तते इदानीं पृथिव्यां गन्धस्य योजनं कर्तव्यम् इति चिन्त्यताम् पृथिव्यां किमर्थं गन्धस्य योजनं क्रियते पृथिव्यां गन्धः अस्त्येव किञ्च पृथिव्यां गन्धम् अर्पयितुं गन्धयुक्तं वस्त्वन्तरं नास्त्येव अतः यद्यद् गन्धवत् तत्सर्वं पृथिवी अतः अनुभवविषयत्वम् आत्मनि नापेक्षितं न च सम्भवति तथापि आत्मस्वरूपं तथैव तिष्ठति अर्पकान्तरराहित्येपि अर्पकान्तरस्य अन्यस्य अर्पकस्य अभावेपि येषां तत् स्वभावता अस्ति गुणादीनां माधुर्यस्वभावता वर्तते तद्वत् मा भूत् तथा अनुभाव्यत्वम् आत्मनः अनुभाव्यत्वं मा भूत् तथापि बोधात्मा तु न हीयते बोधात्मनः अर्थात् बोधः ज्ञानं ज्ञानस्वरूपस्य आत्मनः निराकरणं न सम्भवति अस्मिन् अर्थे श्रुतयः प्रदर्शन्ते अस्मिन् अर्थे इत्यस्य कोऽर्थः आत्मा अनुभवस्वरूपः इत्यस्मिन् अर्थे कुत्र वर्तते स्वयं ज्योतिर्भवत्येषः पुरोस्माद् भासतेऽखिलात् पुरोस्माद् भासतेऽखिलात् तमेव भान्तमन्वेति तद्भासा भास्यते जगत् अनेकाः श्रुतयः सन्ति प्रथमतः पूर्वार्धे स्वयं ज्योतिर्भवत्येषः इति एषः स्वयं ज्योतिर्भवति इति योजनम् एषः स्वयं ज्योतिर्भवति एषः कः आत्मा अयं स्वयं ज्योतिर्भवति पूर्णं श्रुत्यर्थः अस्मिन् वाक्ये सङ्गृहीतः मूलश्रुतिस्तु वर्तते बृहदारण्यकश्रुतिः अत्रायं पुरुषः स्वयं ज्योतिः अत्र इत्युक्तौ श्रुत्युत्तरीत्या स्वप्ने स्वप्ने अयं पुरुषः स्वयं ज्योतिः इति तस्य अर्थः अत्रापि कश्चन प्रश्नः स्यात् आत्मा किं स्वयं ज्योतिः अथवा स्वप्रकाशः स्वप्ने भवति वा तर्हि जागृति वा सुषुप्तौ वा अन्यत्र वा आत्मा न स्वप्रकाशः परप्रकाशः यतः स्वप्ने खलु उक्तम् अत्र स्वप्रकाशः इत्यस्य कोऽर्थः अन्यत्र न तर्हि स्वप्नावस्थायाम् आत्मा स्वप्रकाशः इतरासु अवस्थासु न इति न कुतः अत्र श्रुतेः कः अर्थः विवक्षितः इत्युक्तौ सर्वदापि आत्मा स्वप्रकाशः किन्तु एतत् जागृति वा सुषुप्तौ वा दर्शयितुं न शक्यते सुषुप्तौ तु कोऽपि व्यवहारः एव नास्ति जागृति तु यद्यपि व्यवहारो भवति किन्तु तत्र व्यवहारहेतुभूतः प्रकाशः किं प्रयुक्तः इति स्फुटं निश्चेतुं न शक्यते व्यवहारः जायते तस्मात् व्यवहारहेतुभूतः प्रकाशोऽप्यस्ति प्रकाशः इत्युक्तौ ज्ञानमित्येव अर्थः व्यवहारहेतुभूतः प्रकाशोऽप्यस्ति किन्तु इदम् अर्थात् व्यवहारहेतुभूतः प्रकाशः आत्मकृतः इति निर्णयो न भवति जागृत्काले कारणं तत्र इन्द्रियाणि स्वस्वकार्यं कुर्वन्ति अन्तःकरणमपि कार्यं करोति आत्मा तु वर्तते एव एवं सरि तर्हि योऽयं विषयप्रकाशः जागृत्काले भवति अयं किम् आत्मप्रयुक्तः किम् अन्तःकरणप्रयुक्तः किम् इन्द्रियप्रयुक्तः अथवा सूर्यादयः अपि प्रकाशं जनयन्ति तर्हि अयं विषयप्रकाशः सूर्यादिकृतः तत्र विनिगमनं
स्फुटन् न भवति जागृतावस्थायाम्। अतः श्रुत्या किं क्रियते? यत्र आत्मानं विहाय अन्यत् नास्ति, अन्यदित्युक्तौ अन्तःकरणं वा इन्द्रियं वा सूर्यादयो वा, एतेषां सर्वेषाम् अभावः भवति स्वप्ने। अतः स्वप्ने प्रकाशान्तर अथवा प्रकाशकान्तरकृतः प्रकाशो नास्ति, किन्तु प्रकाशः अस्ति। कः प्रकाशः? स्वप्ने जायमानः तत्तद्विषयानुभव एव प्रकाशः। स च प्रकाशः केन जातः इत्युक्तौ अन्यत् किमपि नोपलभ्यते, प्रकाशस्तु जायते। आत्मानं विहाय अन्तःकरणं वा सूर्यादयो वा इन्द्रियं वा किमपि नास्ति। तथा च प्रकाशकान्तर अभावकालीन प्रकाशः योऽयं स्वप्नकालीनः प्रकाशकान्तर अभावकालीनः विषयप्रकाशः अयम् अवश्यम् आत्मप्रयुक्त एव स्यात्। कुतः? अन्यत् किमपि नास्ति। परिशेषानुमानम् इत्युच्यते। प्रकाशकम् अन्यत् नास्ति, प्रकाशस्तु जायते। तर्हि केन अयं प्रकाशः कृतः? स्वेनैव कृतः। एवञ्च स्वात्मपदार्थः आत्मप्रकाश्यः इति प्रतिज्ञा। हेतुः कः? प्रकाशकान्तर अभावकालीन प्रकाशत्वात्। प्रकाशकम् अन्यत् नास्ति, प्रकाशस्तु जायते, तर्हि अयं प्रकाशः आत्मप्रयुक्तः। इमम् अर्थम् अभिप्रेत्य श्रुतिराह अत्रायं पुरुषः स्वयं ज्योतिः। अग्रे पुरोस्माद् भासते खिलात् इति वर्तते। तत्रापि काचन श्रुतिः अभिप्रेता अस्मात् सर्वस्मात् पुरतः सुविभाति इति नृसिंहपूर्वतापिन्युपनिषत् इति काचित् उपनिषद् वर्तते। तत्र इदं वचनमस्ति। अस्मात् सर्वस्मात् पुरतः सुविभाति। यदिदं लोके भाति वस्तु सर्वस्यापि सर्वस्मादपि अस्मात् पुरतः अग्रे भाति। अतः अग्रे किञ्चित् भाति चेत्, प्रकाशते चेत्, तर्हि यः तदनुसरति सोऽपि प्रकाशं लभते। अग्रे कश्चन प्रकाशः भवेत्, तदा तं प्रकाशं स्वीकृत्य अयमपि प्रकाशवान् भवति। तर्हि अत्र पुरतः प्रकाशमानं किं वर्तते? आत्मा। अतः आत्मा स्वप्रकाशः इत्यस्मिन् अर्थे इयं श्रुतिः उदाहृता। अग्रिमा श्रुतिः तमेव भान्तमन्वेति तद्भासा भास्यते जगत् इति वर्तते। काठकश्रुतिः अत्र विवक्षिता। पूर्णं वाक्यं तत्र कथं वर्तते? न तत्र सूर्यो भाति न चन्द्रतारकं नेमा विद्युतो भान्ति कुतोऽयमग्निः तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं विभाति इति पूर्णं वाक्यम्। तत्र द्वितीयार्धमेव अस्माभिः प्राधान्येन अपेक्षितं। तमेव भान्तम् अन्वेति, आत्मा भाति, आत्मानं भान्तम् अन्यत् सर्वम् अनुभाति। स्वतः भानं कस्य वर्तते? आत्मनः। सः यदा भाति तदा अन्येपि प्रकाशिताः भवन्ति। यथा लोके कश्चन दीपः स्वयं प्रकाशते चेत् तस्य समीपे विद्यमानम् अन्यदपि प्रकाशितं भवति। तद्वदिह आत्मा स्वयमेव भाति, तम् आत्मानम् अनु इतरे पदार्थाः भान्ति, प्रकाशं लभन्ते, प्रकाशिता भवन्ति इत्यस्मिन् अर्थे तमेव भान्तमनुभाति सर्वं तस्य भासा सर्वमिदं भाति। तस्य आत्मनः, प्रकाशस्वरूपस्य आत्मनः अथवा भानस्वरूपस्य आत्मनः भानात् इदं सर्वं भातं भवति, प्रकाशितं भवति इति इदमपि वाक्यं तत्र मुण्डकोपनिषद्यपि अस्ति, एवं कठोपनिषद्यपि वर्तते। पुनः अत्र इदमपि स्फुटीकर्तव्यं।
प्रकाशः इत्युच्यते, अनन्तरं वेदनम् इत्युच्यते, ज्ञानम् इत्युच्यते। एतेषां कः भेदः भवति इति चेत् न कोऽपि भेदः। प्रकाशः योऽयं विषयप्रकाशः तदेव ज्ञानम् इत्युच्यते, तदेव वेदनम् इत्यपि उच्यते। जानाति वेत्ति, विदितृज्ञान इत्येव धातुः, अतः जानाति वेत्ति इति अनयोः समानः अर्थः। तच्च ज्ञानम् अथवा तच्च वेदनं कीदृशम् इति चेत् तच्च विषयप्रकाशरूपम्। अतः विषयः प्रकाशते इत्युक्तौ विषयः ज्ञातो भवति इत्येव अर्थः फलति। अस्मिन्नेव अर्थे अग्रिमं वाक्यम्, येनेदं जानते सर्वं तत् केनान्येन जानताम्, विज्ञातारं केन विद्यात्, शक्तं वेद्येतु साधनम्। अत्रापि श्रुत्यर्थः सङ्गृहीतः। येनेदं जानते सर्वं तत् केनान्येन जानताम्। मूलं वाक्यम् एवमस्ति, येनेदं सर्वं विजानाति तं केन विजानीयात्, विज्ञातारमरे केन विजानीयात् इति व्याख्याने इदं वाक्यं दर्शितम्। बृहदारण्यकोपनिषद्वाक्यम्। येन इदं सर्वं विजानाति लोकः, इदं सर्वं घटपटादिकं वाक्यं वस्तु वाक्यं जगत् येन जानाति आत्मना, तं केन विजानीयात्, तम् आत्मानं केन वा विजानीयात् इत्युक्तौ केनापि विज्ञातुं न शक्यते। स एव अर्थः अग्रिमभागे स्फुटितः। विज्ञातारमरे केन विजानीयात्, आत्मा तु विज्ञाता अस्ति, न तु विज्ञेयः। ज्ञानक्रियायाम् आत्मा कर्तृभूतः न तु कर्मभूतः। आत्मा तु विज्ञाता। यद्यात्मापि विज्ञेयः स्यात्, तर्हि विज्ञाता कः? अन्यस्य विज्ञातप्रभावे आत्मा कथं वा विज्ञेयो भवति। अतः आत्मा कदापि न विज्ञेयः, किन्तु केवलं विज्ञाता। तं केन वा विजानीयात् इत्युक्तौ केनाप्यन्येन विज्ञातुं न शक्यते। अयमर्थः येनेदं जानते सर्वं तत् केनान्येन जानताम् इति पूर्वार्धे स्पष्टम्। तत्र व्याख्याने अर्थः विवृतः। येन साक्षिचैतन्यरूपेण आत्मना इदं सर्वं दृश्यजातं जानते, जानते इति बहुवचनं। प्राणिनः जानते, प्राणिनः जानन्ति। येन चैतन्येन इदं सर्वं दृश्यजातं जनाः जानन्ति। अतएव कठोपनिषदि तत्र येन रूपं रसं गन्धं शब्दान् स्पर्शांश्च मैथुनान् एतेनैव विजानाति, किमत्र परिशिष्यते इत्युक्तौ एतेनैव इत्युक्तौ आत्मना। दृश्यजातं सर्वं यः द्रष्टा पश्यति, तं द्रष्टारं तं ज्ञातारं कथं वा पुनः जानीमः। तं साक्षिणम् आत्मानम् अन्येन केन साक्ष्यभूतेन जडेन जानताम्। आत्मभिन्नं सर्वं साक्ष्यम् इत्युच्यते। आत्मा तु साक्षी, साक्षिणा साक्ष्यं प्रकाश्यते। साक्ष्यं तु स्वयमेव जडं प्रकाशरहितं, तस्मात् अन्यदपि किमपि तत् प्रकाशयितुं न शक्नोति। साक्ष्यभूतेन जडेन जानताम् अवगच्छेयुः, तत्र कर्तृपदं योजनीयं, पुमांसः जनाः इति। अस्यैव वाक्यस्य तात्पर्यमाह इदमपि श्रुतौ वर्तते। विज्ञातारमरे केन विजानीयात्, दृश्यजातस्य ज्ञातारं केन दृश्यभूतेन विद्यात्। दृश्यजातस्य सर्वस्यापि ज्ञाता द्रष्टा आत्मा। तर्हि दृश्येन अयं द्रष्टा कथं दृष्टः स्यात्। यदि दृश्येन अयं द्रष्टापि दृश्येत, तर्हि तत् दृश्यमेव न स्यात्, तदेव द्रष्टुः स्यात्। पुनश्च अयं यदि आत्मा दृश्येत, तर्हि
अयं दृश्यकोटौ अन्तर्भवेत् न तु द्रष्टा स्यात्। तस्मात् द्रष्टा द्रष्टैव, दृश्यं दृश्यमेव। दृश्यजातस्य ज्ञातारं केन दृश्यभूतेन विद्यात् जानीयात् न केनापि जानाति इत्यर्थः। एतावता अस्य श्लोकस्य प्रथमार्धस्य अर्थः वर्णितो भवति। ननु मनसा ज्ञास्यति इत्याशङ्क्याः शक्तं वेद्यं तु साधनं विज्ञातारं केन विद्यात् इत्येतावत्पर्यन्तं जातं। शक्तं वेद्ये तु साधनम् इति अग्रे वर्तते तस्य वर्णनं। साधनं तु ज्ञानसाधनं मनो वेद्ये ज्ञातव्यविषये शक्तं समर्थं न तु ज्ञातर्यात्मनि मनसा आत्मा दृश्येत इति काचित् शङ्का। तदा उच्यते मनस्तु वेदने साधनं भवति। ज्ञानं प्राप्तुं मनः एकं साधनम्, अत एव अन्तःकरणम् उच्यते। यथा च लोके छिदिक्रियायां परशुः साधनं भवति, करणं भवति, न तु स्वयमेव छिदिक्रियारूपः सः। न वा छेदनस्य कर्ता, कर्ता तु अन्य एव वर्तते देवदत्तः। तद्वदिहापि साधनं तु ज्ञानसाधनं मनः वेद्ये ज्ञातव्यविषये शक्तं समर्थं न तु ज्ञातर्यात्मनि। मनसः ज्ञानसाधनस्यापि सामर्थ्यं कुत्र? किं ज्ञापयति मनः इति चेत् ज्ञातव्यं ज्ञापयति। घटादिविषयः ज्ञातव्यः, तस्य घटादिविषयस्य ज्ञानं तु जनयितुं समर्थं वर्तते मनः, न तु ज्ञातारं ज्ञातुं शक्नोति। यथा च लोके परशुः वृक्षस्य भेदनं करोति, न देवदत्तस्य भेदनमेव न करोति। तद्वत् मनः ज्ञानसाधनं घटादिविषयं जानीयात् न तु ज्ञातारमेव आत्मानं जानाति। अतएव तत्र श्रुत्यन्तरं नैव वाचा न मनसा इत्यादि श्रुते। नैव वाचा न मनसा प्राप्तुं शक्यो न चक्षुषा इति वर्तते कठोपनिषत्। मनसापि आत्मा ज्ञातुं न शक्यते। स्वस्यापि ज्ञेयत्वे कर्मकर्तृत्व विरोधाच्च इति भावः। अन्यः दोषः उच्यते, यदि आत्मापि ज्ञेयः स्यात् तर्हि ज्ञाता कः अन्यः? अन्यस्तु कोऽपि ज्ञाता नास्ति, तर्हि अयमेव आत्मा भवतु ज्ञाता। अयं तु ज्ञेयभूतः, कथं पुनः ज्ञाता स्यात्? तथा न द्वयमपि भवतु, स एव ज्ञाता स एव ज्ञेयः। एतत्तु न सम्भवति। यः ज्ञाता सः न ज्ञेयः, यश्च ज्ञेयः सः न ज्ञाता। उभयमिदम् एकत्र न सम्भवति। कर्मकर्तृत्वविरोधः इत्युक्तौ यस्यां क्रियायां यत् कर्मभूतं तदेव तस्यां क्रियायां न कर्तृ, अथवा यस्याः क्रियायाः यः कर्ता सः तस्याः क्रियाया एव कर्म न भवति। कर्ता अन्यः कर्म अन्यत्। देवदत्तः फलं भक्षयति, भक्षणक्रियायां फलं कर्म भवति, देवदत्तः कर्ता। देवदत्तः फलं भक्षयेत्, न स्वात्मानमेव भक्षयति। तद्वत् स्वस्यापि ज्ञेयत्वे कर्मकर्तृविरोधाच्च इत्युक्तम्। एवञ्च विज्ञातारं केन विद्यात् शक्तं वेद्ये तु साधनम् इति जातम्। अग्रे स वेत्ति वेद्यं तत्सर्वं नान्यस्तस्यास्ति वेदिता विदिताभ्यां तत् पृथक् बोधस्वरूपकम् इत्यस्ति। एवं व्याख्यानकाराः तस्य अर्थम् अवतारयन्ति, श्लोकम् अवतारयन्ति। आत्मनः स्वप्रकाशत्व एव स वेत्ति वेद्यं न च तस्यास्ति वेत्ता अन्यदेव तद्विदितात् अथो अविदितादधि इति वाक्यद्वयमपि प्रमाणम् इति मन्यमानः तद्वाक्यद्वयम् अर्थतः पठति। अस्मिन् अर्थे पुनः श्रुत्यन्तरम् उदाह्रियते। आत्मा स्वप्रकाशः इति अवश्यम् अङ्गीकर्तव्यम्। वेदान्तशास्त्रस्य कश्चन अयं महान् सिद्धान्तः यत् आत्मा स्वप्रकाशः।
आत्मनः परप्रकाशत्वं नास्ति। तत्र अनेके आक्षेपाः भवन्ति, समाधानान्यपि सन्ति। वेदान्तिनः श्रुतिम् अवलम्ब्य सिद्धान्तं स्थापयन्ति। श्रुतयः स्फुटम् आत्मनः स्वप्रकाशत्वं निरूपयन्ति इति स्थितौ कथं वा अस्य स्वप्रकाशत्वं निराकर्तुं शक्यते। एवञ्च श्वेताश्वतरोपनिषदि केनोपनिषदि अपि अयमर्थः उक्तः इति व्याख्यानकाराः ग्रन्थकाराश्च वदन्ति। तत्र कुत्र किमुक्तं? श्वेताश्वतरोपनिषदि किमुक्तम् इति चेत् सवेत्ति वेद्यं न च तस्यास्ति वेत्ता तमाहुरिग्र्यं पुरुषं महान्तम् इति गृह्यते। सः इत्युक्तौ कः? आत्मा। सः वेद्यं सर्वं वेत्ति, किन्तु तस्य अन्यः वेत्ता नास्ति। आत्मा सर्वमपि जानाति, किन्तु आत्मानं ज्ञातुं किमपि नास्ति। कुतो नास्ति? आत्मा एक एव चित्स्वरूपः स्वप्रकाशः। चित्स्वरूपस्य स्वप्रकाशस्य आत्मनः अन्यस्य अभावात् अन्यः वेत्ता ज्ञाता कोऽपि नास्ति। अनन्तरं केनोपनिषदि अन्यदेव तद्विदितात् अथो अविदितादधि इति वाक्यद्वयमपि। द्वितीयं वाक्यमिदम्। आत्मा अथवा आत्मतत्त्वम् अत्र नपुंसकलिङ्गे वर्तते। अन्यदेव तद्विदितात्, तत् ब्रह्म अथवा आत्मतत्त्वं विदितात् अन्यत्। अनन्तरम् अथो अविदितादधि, अधि इत्युक्तौ अन्यदित्येव अर्थः। अविदितादपि अन्यत्। आत्मतत्त्वं विदितादन्यत् अविदितादपि अन्यत्। एवमुच्यते चेत् कः अर्थः आयाति इति चेत् विदितम् इत्यस्य कोऽर्थः? वेदनस्य विषयः। वेदनस्य विषयः विदितम् इत्युच्यते। आत्मा वेदनस्य विषयो न भवति। पूर्वोक्तरीत्या स्वयं वेदनस्वरूपः ज्ञानस्वरूपः आत्मा, तस्मादेव आत्मा विदितो न भवति। अतः उच्यते विदितादन्यत्। यथा घटः पटः अथवा वस्त्वन्तरं तत्सर्वं लोके विदितम् इत्युच्यते, तत्तु जडम् इति कारणेन तद्विदितं भवति। आत्मा तु चेतनस्वरूपः, तर्हि आत्मा न विदितः। एवञ्च यज्जडं तद्विदितं भवति, यत्तु चेतनं तन्न विदितं, वेदनस्य विषयो न। यतः वेदनमित्युक्तौ चैतन्यमेव। पूर्वमिदमुक्तं किं नाम वेदनं, किं नाम ज्ञानम् इत्युक्तौ चैतन्यमेव अन्तःकरणवृत्तौ प्रतिबिम्बितं सत् वेदनम् इति वा ज्ञानम् इति वा उच्यते। अतः इदं पुनः तेन न प्रकाश्यते। तर्हि आत्मा अविदितः स्यात् इति शङ्कायाम् उच्यते अविदितादपि अधि अन्यदेव। आत्मा यथा इदानीम् एवं स्वीकुर्मः दृष्टान्तार्थं, भूतले पुरतः घटः वर्तते। सः घटः विदितो भवति। तत्र चक्षुरिन्द्रियसन्निकर्षः जायते घटे, तेन घटः विदितो भवति। अन्यश्च कश्चन घटः वर्तते, देशान्तरे अस्ति। स तु घटः इदानीं सन्निकर्षो नास्ति, तत्र अन्तःकरणवृत्तिः न जायते, तेन सः विदितो न भवति, अविदितः सः। तथा च अस्मिन् देशे विद्यमानः एकः घटः, देशान्तरे विद्यमानः अन्यः घटः, अनयोर्मध्ये अत्र पुरतः विद्यमानः घटः विदितो भवति, देशान्तरे विद्यमानः अविदितः। आत्मानयोर्मध्ये कुत्र अन्तर्भवति? विदितो वा विदितो वा? न विदितः न वा अविदितः। कुतः एवमुच्यते? स्वयं वेदनरूपत्वात् न विदितः। यत् स्वयमेव वेदनरूपं तत् पुनः वेदनस्य विषयो न भवति। अविदितः इति कथम्? अविदितादधीति इति चेत् वेदनरूपत्वादेव। यत् स्वयमेव वेदनरूपं तत् कथं वा अविदितं भवति? यथा लोके अग्निः स्वसम्बद्धे अन्यस्मिन्नपि यदा औष्ण्यं जनयति, तर्हि स्वयं कथम् अनुष्णः भवति अग्निः? यः अग्निः
स्वसम्बद्धे अन्यस्मिन्नपि वस्तुनि औष्ण्यं जनयति सः अग्निः अनुष्णः इति कथम्? तद्वत् यद् वेदनम् अथवा वेदनस्वरूपः आत्मा विषयं जडं विषयमपि प्रकाशयति सः कथम् अप्रकाशितो भवति? अतः अविदितादपि अन्यत्। आत्मा वेदनस्वरूपः स्वप्रकाशः सर्वदा भात्येव प्रकाशत एव तस्मात् अविदितो न इति श्वेताश्वतरोपनिषदि केनोपनिषदि च उक्तं वाक्यद्वयम् अत्र श्लोके उदाहृतं। सवेत्ति वेद्यं तत्सर्वं नान्यस्तस्यास्ति वेदिता। तत्सर्वं वेद्यं सः वेत्ति आत्मा वेत्ति जानाति तस्य अन्यः वेदिता न अस्ति तस्य आत्मनः अन्यः ज्ञाता न अस्ति। केन उपनिषद्वाक्यम् उत्तरार्धे सूचितं विदिता विदिताभ्यां तत् पृथक् बोधस्वरूपकम्। आत्मतत्त्वं तु विदिता विदिताभ्यां अन्यत् बोधस्वरूपकं स्वयं स्वरूपं तत् आत्मतत्त्वम्। अनन्तरं बोधेऽप्यनुभवो यस्य न कथञ्चन जायते तं कथं बोधयेत् शास्त्रं लोष्टं नरसमाकृतिम्। अस्तु, एकवारं भवतां प्रश्नाः सन्ति चेत् पृष्ट्वा अग्रे गच्छामः। किम् अवगम्यमानम् अस्ति वा? कोऽपि क्लेशः अस्ति वा? वदन्तु। न महोदय, इदानीं नास्ति। गतदिनस्य विषये वा अथवा अद्यतनविषये वा? महोदय, गतदिनस्य विषये अस्ति। हा, पृच्छतु। आम्। अत्र श्लोकः अस्ति कर्तृत्वकरणत्वाभ्यां क्रियते इति। पुनः उच्यताम्। कर्तृत्वकरणत्वाभ्यां विक्रियते तान्तरिन्द्रियं विज्ञानमनसान्तः बहिश्चैते परम्परा। श्लोकसङ्ख्या का भवति? 8। हा, अस्तु, पश्यामि एकक्षणम्। कर्तृत्व तदेव खलु, कर्तृत्वकरणत्वाभ्यां विक्रिये तान्तरिन्द्रियम् इदेमेव खलु? आं महोदय। अस्य अर्थः वक्तव्यः इति वा? आम्। शृण्वन्तु, तत्र पुनः व्याख्यानमपि स्वीकृत्य वदामि। एवं तत्र व्याख्याने स्फुटम् उक्तं। प्रथमतः तत्र जातम् आक्षेपं दर्शयन्ति। ननु मनोबुद्ध्योः अन्तःकरणत्व अविशेषात् मनोमय विज्ञानमय रूपेण कोशद्वयकल्पना अनुपपन्ना। एकः स्थूलदेहः वर्तते, सः एकः कोशः। एवं मुख्यप्राणः एकः वर्तते, तदर्थं सः अन्यः प्राणमयः कोशः। इत्येवं यदा एकं किञ्चित् वर्तते चेत् कोशरूपेण सः एकः कोशः इति पूर्वं न वदामः। इदानीं तृतीयपर्याये चतुर्थपर्याये च अन्तःकरणं कोशः इत्युच्यते। किन्तु अन्तःकरणम् एककोशरूपेण न व्यवहृतं। मनोमयकोशः विज्ञानमयकोशः इति द्वयं कृतम्। अयं विभागः कुतः? मनोमयः इत्यत्रापि मनः तदन्तःकरणमेव। एवं विज्ञानमयः इत्यत्रापि विज्ञानं नाम बुद्धिः, बुद्धिरपि अन्तःकरणमेव। तर्हि मिलित्वा इदं द्वयमपि एकः कोशः भवति, कथं कोशद्वयम् इति शङ्का। तदा समाधानं वदति कर्तृत्वकरणत्वाभ्यां भेदसद्भावात् घटत एव मनोमयत्वादिभेद इत्याह। यद्यपि अन्तःकरणम् एकं,
पूर्वमुक्तं रूपद्वयं तस्य वर्तते। अंतःकरणं यदा बुद्धिः भवति अर्थात् मनोविमर्शरूपं स्यात् बुद्धिः स्यात् निश्चयात्मिका इति प्रागुक्तम्। बुद्धिरूपं यदा गृह्णाति बुद्धिरूपे यदा अंतःकरणं तिष्ठति तदा तत् कर्ता इत्युच्यते। अत एव अत्र कोशानां निरूपणार्थं या तैत्तरीयश्रुतिः वर्तते तत्र विज्ञानं यज्ञं तनुते कर्माणि तनुतेऽपि च। तत्र विज्ञानं नाम बुद्धिः। बुद्धेः कर्तृत्वम् उक्तम्। बुद्धिः कर्त्री भवति। अचेतना तत्र कथं कर्तृत्वम् इति चेत् अचेतनायामपि बुद्धौ चैतन्यस्य प्रतिबिम्बवशात् सा बुद्धिः चैतन्यवती भवति। तेन सा बुद्धिः कर्तृस्थाने तिष्ठति। मनः किं? मनस्तु करणं। करणमित्युक्तौ तत्र जायमानायाः क्रियायाः प्रकृष्टं साधनं। यथा मनसा यथा न्यायशास्त्रे उच्यते सुखाद्युपलब्धिसाधनम् इन्द्रियं मनः। सुखाद्युपलब्धौ अर्थात् सुखादीनाम् अनुभवे अनुभवः वर्तते आत्मनः। आत्मा तु अनुभविता। करणं किं? साधनं किम् इति चेत् मनः। एवञ्च मनः करणम् एवमेव विज्ञानं कर्तृ अथवा बुद्धिः कर्त्री इति एकस्यैव अंतःकरणस्य रूपद्वयसत्वात्। यथा वा लोके एकस्य एव मृदः घटः इति एकं कार्यं जायते, शरावः इति अपरं कार्यं जायते। यथा वा सुवर्णम् एकं भवति तदेव सुवर्णं कुण्डलरूपं प्राप्नोति अथवा केयूररूपं प्राप्नोति। तद्वदेव एकम् अंतःकरणं रूपद्वयं प्राप्नोति। यदा कर्तृरूपे तिष्ठति तदा विज्ञानं बुद्धिः, यदा करणं भवति तदा मनः इति अयमेव अर्थः। कर्तृत्वकरणत्वाभ्यां विक्रियते इत्यर्थः। विक्रियेत इत्युक्तौ तत्र आक्षेपः क्रियते इति न। अन्तरिन्द्रियम् अंतःकरणं कर्तृत्वकरणत्वाभ्यां विक्रियेत, विकारं प्राप्नोति, परिणामं प्राप्नोति। तदा विज्ञानमनसि अन्तर्बहिश्चैते परस्परं। तदानीं बहिस्तिष्ठति करणम्, अन्तः तिष्ठति कर्ता। मनः बहिः तिष्ठति। कोशकल्पनायां मनः बहिः आदौ भवति, ततोऽप्यन्तः वर्तते बुद्धिः। लोकेऽपि कर्तृकरणयोर्मध्ये बहिर्भवति करणम्, अन्तः भवति कर्ता। तद्वत् अत्र कर्तृरूपा बुद्धिः अन्तः, अनन्तरं विज्ञानं तदेव मनस्तु करणभूतम्। अतः कोशद्वयं, रूपद्वयस्य सत्त्वात् कोशद्वयं भवति। अस्तु महोदय। अन्यत्? इदानीं नास्ति महोदय। अस्तु, पुनः श्वः प्रश्नान् पृच्छन्तु। अत्र प्रश्नान् भवन्तः पृच्छन्ति चेत् भवद्भिः अत्र अस्मिन् विषये अवधानं दत्तं, भवन्तः पठन्तः सन्ति इति ज्ञायते। यदि प्रश्नाः नैव आयान्ति तदा भवताम् अत्र कियान् प्रवेशः जातः, कियत् अवगमनं जातम् इति तु न ज्ञायते। अस्तु, अद्यतनपाठं समापयामः। अस्तु महोदय। नमः श्री शंकरानंद गुरुपादाम्बुजन्मने सविलास महामोह ग्राह ग्रासैक कर्मणि। अस्तु, वदतु संजीव। ॐ शान्ति शान्ति शान्तिः। हरिः ॐ तत्सत्। श्रीरामकृष्णार्पणमस्तु।
यथाग्निर्दाहिका शक्ति रामकृष्णे स्थिता हिया सर्वविद्या स्वरूपान्ता शारदा